म् श्रीपरमात्मने नमः अथ सप्तमोऽध्यायः श्रीभगवानुवाच मय्या पार्थ योगं युञ्जन्मदाश्रयः असंशयम् समग्रम् माम् यथा ज्ञास्यसि तच्छृणु ज्ञानम् तेऽहंसविज्ञानम् इदम् वक्ष्याम्यशेषतः यज्ञात्वा नेहभूयो ज्ञातव्यमवशिष्यते मनुष्याणाम् सहस्रे कश्चिद्यतति सिद्धये यततामपि सिद्धानाम् कश्चिन्माम् वेत्तितत्त्वतः भूमिरापो नलो वा युःखम् मनो बुद्धिरेव च अहङ्कार इतीयम् मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्याम् प्रकृतिम् विद्धि मे पराम् जीवभूताम् महाबाहो धार्यते जगत् एतद्यो नीनिभूतानि सर्वाणि व्युपधारय अहम् कृत्स्नस्य जगतः प्रभव प्रलयस्तथा मत्तः परतरम् नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदम् प्रोतम् सूत्रे मणिगडा इव रसोऽहमत्सु कौन्तेयप्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः के पौरुषम् नृषु पुण्यो गन्धः पृथिव्याम् च तेजश्चास्मिपि भावसौ जीवनम् सर्वभूतेषु तपश्चास्मि तपस्विषु बीजम् माम् सर्वभूतानाम् विद्धि पार्थसनातनम् बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलम् बलवताम् चाहम् कामरागविवर्जितम् रुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव भावा राजसास्तामसाश्च ये मत्त एवेति तान्विद्धि न त्वहम् तेषु ते मयि त्रिभिर्गुणमयैर्भावै एभिः सर्वमिदम् जगत् मोहितम् नाभिजानाति मामेभ्यः परमव्ययम् हेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेताम् तरन्ति ते दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमा। मायया परुतज्ञाना आसुरम् भावमाश्रिताः चतुर्विधा भजन्ते माम् जनाः सुहृदिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभाम् ज्ञानी इत्ययुक्त एकभक्तिर्विशिष्यते हि ज्ञानिनोत्यर्थम् अहम् स च मम प्रियः उदाराः सर्व एवैते ज्ञानीत्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमाम् गतिम् बहूनाम् जन्मनामन्ते ज्ञानवान्माम् प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः कामैस्तैस्तैरुतज्ञानाः प्रपद्यन्ते न्यदेवताः न्तम् नियममास्थाय प्रकृत्या नियता स्वया यो यो याम् याम् तनुम् भक्त श्रद्धयार्चितुमिच्छति तदस्य तस्याचलाम् श्रद्धाम् तामेव विदधाम्यहम् सतया श्रद्धया युक्तस्तस्याराधनमीहते नभते च ततः कामान्मयैव विहितान्मितान् अन्तवत्तु फलम् तेषाम् तद्भवत्यल्पमेधसाम् देवान् वयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तम् व्यक्तिमापन्नम् मन्यन्ते मामबुद्धयः मजानन्तो ममाव्ययमनुत्तमम् नाहम् प्रकाशः सर्वस्य योगमायासमावृतः मूढोऽयम् नाभिजानाति लोको मामजमव्ययम् वेदाहम् समतीता निवर्तमाना चार्जुन भविष्याणि च भूतानि माम् तु वेद न कश्चन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहम् सर्गे यान्ति परन्तपेषाम् त्वन्तगतम् पापम् जनानाम् पुण्यकर्मणाम् ते द्वन्द्वमोहनिर्मुक्ता भजन्ते माम् दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः अध्यात्मं अध्यात्मम् कर्म चाखिलम् साधिभूताधिदैवम् माम् साधियज्ञम् च ये विदुः लेऽपि च माम् ते विदुर्युक्तचेतसः हरि ओम् तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः श्रीकृष्णार्पणमस्तु हरये नमः हरये नमः हरये नमः